प्राणस्तथानुगमात् इति अस्मिन् अधिकरणे को विशेषः इति मया ह्यः एव उक्तं। प्रतर्दनाधिकरणम् इति अत्र संज्ञा दीयते। सामान्यतः अधिकरणानां संज्ञा सूत्रघटकं व्यावर्तकपदम् आदाय क्रियते। प्रायेण आद्यपदं स्वीकृत्य आकाशाधिकरणं प्राणाधिकरणम् इति किं जातं, पूर्वमेव एकम् अधिकरणम्, अत एव प्राणः इति अधिकरणं गतम्। अतः इदमपि पुनः प्राणाधिकरणम् इत्युक्ते किम् इति अवगन्तुं न शक्यते इति कृत्वा केचन किं कुर्वन्ति, इन्द्रप्राणाधिकरणम् इति व्यवहरन्ति। इन्द्रप्राणाधिकरणम् इति किमर्थम् इत्युक्ते अत्र इन्द्रः उपदेष्टा वर्तते, तदादाय इन्द्रप्राणाधिकरणम् इति कुर्वन्ति। तदपेक्षया प्रतर्दनाधिकरणम् इति प्रसिद्धं। तत् कुतः इत्युक्ते अत्र प्रकरणोपक्रमे विद्यमानं पदं प्रतर्दनः इति पदं। यदि सूत्रोपक्रमे विद्यमानं पदं व्यावर्तकं नास्ति तर्हि विषयवाक्यस्य अथवा प्रकरणस्य उपक्रमे विद्यमानं पदं स्वीकृत्य अधिकरणस्य नाम व्यवह्रियते इत्येव सामान्यतः रीतिः तथा अस्ति। नाम्नः विषये तथा किमपि आग्रहो नास्ति, नास्ति, न कृतं। भाष्यकारैः तथा नाम व्यवहारो न कृतः, तस्मात् तत्र कोऽपि सम्प्रदायः इति किमपि नास्ति, सौकर्यानुसारेण व्यवहारः इत्येव अस्ति। कौशीतकीब्राह्मणोपनिषदि इन्द्रप्रतर्दनाख्यायिका इति। इन्द्रप्रतर्दनयोः, प्रतर्दनः इति कश्चन असुरः, इन्द्रप्रतर्दनयोः संवादरूपा काचन आख्यायिका वर्तते कौशीतकीब्राह्मणोपनिषदि। ब्राह्मणभागे अस्ति। प्रतर्दनो ह वै दैवोदासिः इन्द्रस्य प्रियन्धाम उपजगाम युद्धेन च पौरुषेण च इत्यारभ्य आम्नात। इदम् अत्र विषयवाक्यं नास्ति, प्रकरणस्य उपक्रमे अस्ति। अत्र प्रतर्दनः इति कश्चन असुरः दैवोदासिः, दिवोदासस्य अपत्यं पुमान्, सः इन्द्रस्य प्रियं धाम, इन्द्रस्य साम्राज्यम्, इन्द्रलोकं गतवान् युद्धेन च पौरुषेण च इत्यारभ्यते। तत्र इन्द्रस्य अयं प्रीतिपात्रम् अभूत्, तथा अत्र तथा केनापि कारणेन तथा इन्द्रस्य प्रीतिः अस्य विषये जाता। युद्धेन गतः, तत्र युद्धं कृत्वा युद्धेन गतः इत्येव, युद्धाय वा गतः स्यात्, तत्र गतः तावदेव तात्पर्यम्। इदानीम् अत्र इन्द्रस्तु तत्त्वज्ञानी अस्ति, इन्द्रस्तु योग्यः। अत्र इन्द्र एव उपदेष्टा, सः तत्त्वज्ञानी वर्तते। तस्य सकाशे अयं नाम इन्द्रः इमं वदति, यं त्वं वरं वृणीष्व इति वदति। वरं वृणीष्व, यत् तव अभीष्टं तत् वृणीष्व इति इन्द्रः प्रतर्दनं वदति। प्रतर्दनः किं वदति इत्युक्ते, अस्तु भवानेव यदि इच्छति तत् ददातु इति वदति। तदानीम् एकम् उपासनम् उपदिशति, तदेव अस्माकं विषयवाक्यं। तस्यां श्रूयते स होवाच प्राणोऽस्मि प्रज्ञात्मा तं माम् आयुरमृतमित्युपास्व इति। स होवाच इदमेव विषयवाक्यं। सः इन्द्रः उवाच प्राणोऽस्मि प्रज्ञात्मा, अहं प्राणः अस्मि, प्रज्ञात्मा अस्मि, तं मां, तादृशं माम् आयुः अमृतम् इति उपास्व। आयुः इति उपास्व, अमृतम् इति उपास्व इति एकम् उपासनम् उपदिशति इन्द्रः प्रतर्दनं प्रति। अत्र प्राणशब्दः वर्तते। अत्र इन्द्रः कस्य उपासनं विधत्ते इति विचार्यमाणे प्राणस्य उपासनं वा
अथवा इन्द्रस्यैव उपासनं वा अथवा परमात्मनः उपासनं वा अथवा अन्यस्य कस्यापि उपासनं वा इति महती जिज्ञासा अत्र कर्तव्या अस्ति। ज्ञायते खलु? यतः वाक्यम् एतावदेव, सः उवाच, सः ह उवाच प्राणोऽस्मि, इन्द्रः उवाच अहं प्राणः अस्मि, अहं प्रज्ञात्मा अस्मि, तं माम् उपास्व, माम् उपास्व इति इन्द्रः बोधयति, वदति। तत्र उत्तरत्रापि अथ खलु प्राण एव प्रज्ञात्मा इदं शरीरं परिगृह्य उत्थापयति इति मया आयुः इति उपास्व, आयुः इति लोके प्रसिद्धं खलु, आयुः इति उपास्व, अमृतम् इति उपास्व इति, अमृतत्वेन चिन्तया, आयुष्त्वेन चिन्तया इति अर्थः। यथाश्रुतार्थमेव स्वीकरोतु। इदानीं संशयः खलु उत्थापनीयः। तर्हि अत्र कस्य उपासनम् इन्द्रेण इदानीम् उपदिष्टम् इति झटिति निर्णयितुं न शक्यते। तत्र प्राणस्यैव उपासनं, पञ्चवृत्तेः प्राणस्यैव उपासनम् इन्द्रेण उपदिष्टम् इति पूर्वपक्षः। कुतः उत्तरत्रापि प्राणस्य लिङ्गं वर्तते। अथ खलु प्राण एव प्रज्ञात्मा इदं शरीरं परिगृह्य उत्थापयति इत्यस्ति। प्राण एव प्रज्ञात्मा इत्युक्त्वा इदं शरीरं परिगृह्य उत्थापयति इत्येकं लिङ्गं ददाति श्रुतिरेव स्वयम्। इदं शरीरं परिगृह्य उत्थापयति, कस्य? प्राणस्य शक्तिः खलु सा। प्राणकार्यं शरीरस्य उत्थापनादिकम्। अतः प्राणस्य क्षये शरीरस्य उत्थापनं कर्तुं वयं न शक्नुमः। तस्मात् इदं शरीरं परिगृह्य उत्थापयति इति प्राणस्य लिङ्गं, प्राणवायोः लिङ्गम् अत्र अस्ति। तथा न वाचं विजिज्ञासीत वक्तारं विद्यात् इत्यादि च अस्ति अग्रे। वाचं विजिज्ञासी, न वाचं विजिज्ञासीत, वाचं न उपासीत, वक्तारं विद्यात्, वक्तारम् उपासीत इति अस्ति इत्यादि वर्तते। अन्ते च स एष प्राण एव प्रज्ञात्मा आनन्दः अजरः अमृतः इत्यादिकम् अस्ति। आनन्दः, प्राणः प्रज्ञात्मा, आनन्दः अजरः अमृतः इत्यादि अस्ति। एवं रूपेण बहूनि वाक्यानि तत्र सन्ति। तत्र संशयः, किमिह प्राणशब्देन वायुमात्रम् अभिधीयते उत देवतात्मा उत जीवः अथवा परं ब्रह्म इति। कुतः सर्वेषां लिङ्गानि वर्तन्ते। प्राणवायोः लिङ्गमस्ति, अथवा इन्द्र एव माम् उपास्व इति वदति, तर्हि इन्द्रस्य उपासनं, देवतात्मा इन्द्रः। इति इन्द्रः खलु वदति माम् उपास्व। कथम्? अहं प्राणः माम् उपास्व। मां चिन्तया, प्राणत्वेन मां चिन्तया इति न भवति वा? प्राणत्वेन मां चिन्तया इत्युक्ते इन्द्रस्य उपासनं प्राणत्वेन रूपेण कुरु इत्यपि अर्थः लभ्यते। तर्हि देवतात्मा इन्द्रः, इन्द्राख्या देवता अत्र उपास्या इत्यपि भाति। अथवा जीवः, सामान्यतः जीवः कश्चन उपास्यः इति भाति, तद् उच्यते कुतः इति। अथवा परं ब्रह्म इति, परमात्मा इत्यपि भाति। तत्र किं कारणम् इति चेत् आनन्दः अजरः अमृतः इत्यादि अन्ते उपसंहारकाले परमात्मनः लिङ्गं वर्तते। ननु अत एव प्राणः तदागच्छति, अग्रे आगमिष्यति। अत एव प्राणः इत्यत्र वर्णितं प्राणशब्दस्य ब्रह्मपरत्वम् इहापि च ब्रह्मलिङ्गमस्ति। आनन्दः अजरः अमृतः इत्यादि किल। प्राणाधिकरणे ब्रह्मणो लिङ्गं वर्तते इति कृत्वा प्राणशब्दप्रतिपाद्यः परमात्मा इति निर्णीतम्। अत्रापि ब्रह्मलिङ्गमस्ति, तर्हि निर्णयः क्रियतां। कथमिह पुनः संशयः सम्भवति? अनेकलिङ्गदर्शनादिति ब्रूमः। न केवलम् इह ब्रह्मलिङ्गमेव उपलभ्यते, अस्ति हि इतरलिङ्गान्यपि, सन्ति हि इतरलिङ्गान्यपि।
मामेव विजानीहि इति इन्द्रस्य वचनं देवतात्मलिङ्गम् इदं शरीरं परिगृह्य उत्थापयति इति प्राणलिङ्गं न वाचं विजिज्ञासीत वक्तारं विद्यात् इति जीवलिङ्गम् इदं जीवलिङ्गत्वेन स्वीकृतं वक्ता वाचं न विजिज्ञासीत वक्तारं विद्यात् वक्ता इत्युक्ते जीवः इति इत्यादि जीवलिङ्गम् अतः उपपन्नः संशयः तस्मात् संशयो भवति तत्र तर्हि किं कर्तव्यं किमपि नियामकं नास्ति चेत् किं किम् आपाततः किं ब्रह्मलिङ्गमस्ति अनेकानि लिङ्गानि सन्ति तद् न इति निश्चित्य ब्रह्मलिङ्गमेव अत्र आनन्द इति निश्चित्य आनन्दो अजरामृता इति ब्रह्मलिङ्गमेव अन्येषां इतरेषां परित्यागः कृतः खलु पूर्वाधिकरणे सर्वं परित्यज्य निर्णयः जातः आनन्द इति न प्राणाधिकरणे अन्येषां लिङ्गानि न सन्ति प्राणश्रुतिरस्ति तावदेव इतरेषां लिङ्गानि न सन्ति प्राणाधिकरणे अन्येषां लिङ्गानि न सन्ति ब्रह्मलिङ्गमेव अस्ति श्रुतिरस्ति प्राणः इति भूत वायुविशेषे रूढशब्दः वर्तते इतरेषां लिङ्गानि न सन्ति अत्र कः विशेषः इतरेषां लिङ्गमपि निर्णायकं नास्ति इदानीम् अत एव प्रश्नः अन्यथा लिङ्गेन निर्णयः कर्तुं शक्यते तर्हि किं कर्तव्यं लिङ्गस्य अनिर्णायकत्वे श्रुत्या निर्णयः कर्तव्यः श्रुतिर्नाम वाचकशब्दः तर्हि प्राणः इति कस्य वाचकशब्दः भूतप्रायुः पञ्चवृत्तेः प्राणस्य वायुविशेषस्य वाचकशब्दः तस्मात् प्रसिद्धेर्वायुः प्राणः इति प्राप्ते उच्यते सिद्धान्तः प्राणशब्दं ब्रह्मविज्ञेयं कुतः तथानुगमात् इति इदानीं सिद्धान्तः कथं क्रियते इत्युक्ते उपक्रमोपसंहाराभ्यां निर्णयः क्रियते उपक्रमोपसंहाराभ्याम् इदं ब्रह्मणः प्रकरणम् इति निश्चित्य परमात्मा एव अत्र ब्रह्मैव अत्र उपास्यम् इति निर्णयः क्रियते तथा हि पौर्वापर्येण पर्यालोच्यमाने वाक्ये पदार्थानां समन्वयः ब्रह्मप्रतिपादनपरः उपलभ्यते एवमेव वाक्यमासीत् समन्वयाधिकरणेपि समन्वयाधिकरणे तत्तु समन्वयात् इत्यत्र पौर्वापर्येण पर्यालोच्यमाने ब्रह्मप्रतिपादनपरः समन्वयः श्रूयते किं पश्यतु समन्वयाधिकरणे आरम्भे तु शब्दः पूर्वपक्षव्यावृत्त्यर्थः समन्वयात् सर्वेषु वेदान्तेषु वाक्यानि तात्पर्येण एतस्य अर्थस्य प्रतिपादकत्वेन समनुगतानि पौर्वापर्येण पर्यालोच्यमाने इति नास्ति वा अस्तु स एव अर्थः अत्रापि पौर्वापर्येण पर्यालोच्यमाने वाक्ये पदार्थानां समन्वयः ब्रह्मप्रतिपादनपरः उपलभ्यते कथम् इत्युक्ते उपक्रमे तावत् वरं वृणीष्व इति इन्द्रेण उक्तः प्रतर्दनः परमं पुरुषार्थं वरम् उपचिक्षेप इदं पूर्वं नोक्तम् इदानीम् उद्घाट्यते किमासीत् मया उक्तं खलु प्रतर्दनः इति कश्चन इन्द्रलोकं गतवान् इन्द्रस्य प्रीतिं प्राप्तवान् सः पृच्छति इन्द्रः इदानीं वरं वृणीष्व इति इन्द्रेण उक्तः प्रतर्दनः वरं स्वीकुरु इति प्रतर्दनः इन्द्रेण उक्तः तदा प्रतर्दनः किं वरं पृष्टवान् यथा नचिकेताः पृष्टवान् तद्वत् परमं पुरुषार्थं वरमुपचिक्षेप परमपुरुषार्थः एव वरत्वेन पृष्टवान् कथं वाक्यं त्वमेव मे वृणीष्व यं त्वं मनुष्याय हिततमं मन्यसे इति त्वमेव मे वृणीष्व त्वमेव मे वरं यच्छ यं वरं त्वं मनुष्याय हिततमं मन्यसे सर्वापेक्षया हिततमं यत् तव मते तव अभिप्रेतं तत् त्वमेव निश्चित्य प्रयच्छ इति अयम् उक्तवान् इदानीं तस्मै प्रतर्दनाय हिततमत्वेन उपदिश्यमानः प्राणः
कथं परमात्मा न स्यात् इति। अवश्यं परमात्मा एव स्यात्। अयम् एकः निर्णयः क्रियते भाष्यकारैः। इन्द्रेण इदानीं हिततमं किल वक्तव्यं, परमपुरुषार्थः हिततमं हिततमत्वं परमपुरुषार्थसाधनत्वम् अथवा परमपुरुषार्थत्वं वा वक्तव्यं। हिततमत्वेन उपदिश्यमानः प्राणः, प्राणः इदानीम् उपास्यत्वेन उपदिश्यते। सः प्राणः हिततमः भवेत्। हिततमो भवेत् इत्युक्ते परमपुरुषार्थसाधनं भवेत् अथवा परमपुरुषार्थो वा भवेत्। तेन किं ज्ञायते, परमात्मा एव इति वक्तुं शक्यते। कथं परमात्मनः परमपुरुषार्थ, अत्र हिततमत्वं परमपुरुषार्थसाधनत्वम् इत्युच्यते चेत् परमात्मनि अस्ति वा? अस्ति। मोक्षकारणीभूतज्ञानविषयत्वेन, मोक्षकारणीभूतं ज्ञानं परमपुरुषार्थसाधनं, तद्विषयत्वेन परमात्मनि परमपुरुषार्थसाधनत्वव्यवहारः कर्तुं शक्यते। अथवा मोक्षस्वरूपं परमात्मस्वरूपमेव इति कृत्वा परमपुरुषार्थत्वं च वर्तते इति। हिततमत्वं नाम परमपुरुषार्थसाधनत्वमिति वा परमपुरुषार्थत्वमिति वा स्वीक्रियताम्, उभयथापि तत् परमात्मनि सङ्गच्छते। तस्मात् हिततमत्वेन उपदिश्यमानः प्राणः कथं परमात्मा न स्यात्, अवश्यं परमात्मा एव भवितुमर्हति। न हि अन्यत्र परमात्मविज्ञानात् हिततमप्राप्तिरस्ति, तमेव विदित्वा अतिमृत्युमेति नान्यः पन्था विद्यते अयनाय इत्यादि श्रुतिभ्यः। तथा स यो मां वेद न ह वै तस्य केनचन कर्मणा लोको मीयते न स्तेयेन न भ्रूणहत्यया इत्यादि च ब्रह्मपरिग्रहे घटते। पश्यतु, लिङ्गम् अपि अस्ति इति। लिङ्गान्यपि परमात्मनि अनन्यथा सिद्धानि लिङ्गानि सन्ति। अत्र किं भवति, परमात्मनः अनन्यथा सिद्धानि लिङ्गानि न सन्ति इति न, अन्येषामपि लिङ्गानि सन्ति इति कृत्वा क्लेशो जातः। परमात्मनः लिङ्गानि कानि सन्ति अत्र इत्युक्ते उच्यते, स यो मां वेद न ह वै तस्य केनचन कर्मणा लोको मीयते न स्तेयेन न भ्रूणहत्यया इति। परमात्मज्ञानं यस्य प्राप्तं, यः मां वेद, माम् इत्युक्ते इदानीं परमात्मानं यः वेद, तस्य केनचन कर्मणा लोको मीयते, तस्य कस्य कर्मणः तस्य फललेपो न भवति, न स्तेयेन न भ्रूणहत्यया। महापापं कृत्वापि, लोकप्रसिद्धं महापापं कृत्वापि तस्य फललेपो न भवति इत्युच्यते। एतत् सर्वं कदा घटते, ब्रह्मपरिग्रहे एव घटते। स्तेयं चौर्यं तस्यापि फलं न लिप्यते इति कथनेन किं ज्ञायते, परमात्मज्ञाने खलु एवं फलं भवति, अन्यज्ञाने न भवति। यतः संसारित्वं नष्टं चेदेव इदम् उपपादयितुं शक्यते। संसारिणस्तु प्रियाप्रिययोः अपहतिर्नास्त्येव। ब्रह्मविज्ञानेन हि सर्वकर्मक्षयप्रसिद्धः, क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे इत्यादिषु श्रुतिषु। अतः परमात्मैव अत्र उपास्यम् इति वक्तुं युज्यते। प्रज्ञात्मत्वं च ब्रह्मपक्षे एव उपपद्यते। प्रज्ञात्मत्वं, प्रज्ञास्वरूपत्वं, ज्ञानात्मकत्वम् इत्यर्थः। जीवपरिग्रहेपि घटते, देवतापरिग्रहेपि घटते, परन्तु परमात्मपरिग्रहे अत्यन्तं घटते निरुपाधिकज्ञानरूपत्वात्। शुद्धस्य ब्रह्मणः निरुपाधिकज्ञानरूपत्वात् तत्परिग्रहे अवश्यं घटते। न हि अचेतनस्य वायोः प्रज्ञात्मत्वं सम्भवति, वायोः प्रज्ञात्मत्वं न सम्भवति। अचेतनस्य वायोः वायुपरपूर्वपक्षः कृतः मुख्यपूर्वपक्षत्वेन, तत्तु न घटते इति जातं। तथा उपसंहारेपि आनन्दः अजरः अमृतः इत्यानन्दत्वादीनि न ब्रह्मणो अन्यत्र सम्भवन्ति। सम्यक् न सम्भवन्ति। जीवेपि भवति, अन्यत्रापि भवति कथञ्चित्, परन्तु निरुपाधिक आनन्दत्वं,
इदमेव मया उक्तं निरुपाधिकज्ञानत्वं निरुपाधिक आनन्दत्वं च शुद्धस्य ब्रह्मणः परिग्रहे सम्यक् घटते। स न साधुना कर्मणा भूयान् भवति नो एव असाधुना कर्मणा कनीयान् एष ह्येव साधुकर्म कारयति तं यमेभ्यो लोकेभ्यः उन्निनीशते एष उ एव असाधुकर्म कारयति तं यमेभ्यो लोकेभ्यः अधो निनीशते इति। एष लोकाधिपतिरेष लोकेशः इति च इदं सर्वं परमात्मपरिग्रहे घटते इत्यादीनि वाक्यानि तत्र सन्ति। पश्यतु, स न साधुना कर्मणा भूयान् भवति, सः ब्रह्मज्ञानी साधुना कर्मणा भूयान् वर्धितः न भवति, नो एव असाधुना कर्मणा कनीयान् असाधुकर्म कृत्वा अवरोपि न भवति। कुतः? एष ह्येव साधुकर्म कारयति। मुक्तस्य तु परमात्मभावं स्वीकृत्य वदति, एष एव अन्यान् साधुकर्म कारयति, परमात्मा कारयति इति। एष ह्येव साधुकर्म कारयति तं यमेभ्यो लोकेभ्यो उन्निनीशते, एभ्यः लोकेभ्यः यः यम् उन्नेतुमिच्छति तं साधुकर्म कारयति परमात्मा। एष ह्येव असाधुकर्म कारयति, एष उ एव असाधुकर्म कारयति तं यम् एभ्यो लोकेभ्यो निनीशते, अधो निनीशते, अधो लोकं नेतुमिच्छति यं तम् असाधुकर्म कारयति। अत्र कर्मणां कर्मानुसारेण फलं ददाति तात्पर्यं तावदेव, अन्यथा पक्षपातित्वं स्यात्, यथाश्रुतार्थो न विवक्षितः। अस्याः श्रुतेर्विषये अन्यत्र इतोपि विचारः अस्ति, तदा वक्ष्यामि इति। एष लोकाधिपतिरेष लोकेशः इति च सर्वमेतत् परस्मिन् ब्रह्मणि आश्रीयमाणे अनुगन्तुं शक्यते न मुख्ये प्राणे तस्मात् प्राणो ब्रह्म इति निर्णयः कृतः। इदानीं न वक्तुरात्मोपदेशादिति चेद् अध्यात्मसम्बन्धभूमा ह्यस्मिन् इति। नाम इन्द्र एव उपास्यः इति पक्षं पुनरुत्थाप्य परिहरति। इन्द्रदेवतायाः अत्र उपास्यत्वं पुनरुत्थाप्य परिहरति। यदुक्तं प्राणो ब्रह्मेति तदाक्षिपति, न परं ब्रह्म प्राणशब्दं कस्मात् वक्तुरात्मोपदेशात्। वक्ता हि इन्द्रः, वक्ता नाम अत्र उपदेष्टा इन्द्रः खलु। वक्ता हि इन्द्रो नाम कश्चित् विग्रहवान् देवताविशेषः, कश्चित् विग्रहवान् देवताविशेषः। सः किं करोति? स्वम् आत्मानं प्रदर्दनाय आचचक्षे, आत्मानमेव उपदिशति सः उपास्यत्वेन, माम् उपास्व इति किल वदति। तर्हि स्वम् आत्मानं प्रतर्दनाय आचचक्षे मामेव विजानीहि इति उपक्रम्य प्राणोऽस्मि प्रज्ञात्मा इति अहङ्कारवादेन, अहङ्कारवादेन इत्युक्ते अस्मि इति वादः। अहमस्मि प्राणः, अहमस्मि प्रज्ञात्मा, तं माम् उपास्व अस्मत् शब्दस्य प्रयोगं कृत्वा उपदिशति। आत्मानमेव उपदिशति इत्यर्थः, तावदेव। स्वमेव उपदिशति उपास्यत्वेन। स एषः आत्मा नाम परमात्मा इति न, इन्द्रमेव उपदिशति इत्यर्थः। स एष वक्तुरात्मत्वेन उपदिश्यमानः, कथम् उपदिश्यमानः प्राणः कथं ब्रह्म स्यात्? न हि ब्रह्मणो वक्तृत्वं सम्भवति। शुद्धस्य ब्रह्मणः वक्तृत्वं नैव सम्भवति। अवागमना इत्यादि श्रुतिभ्यः अवाक् अमनाः इत्यस्ति, तस्मात् तस्य अवाक्त्वात् वक्तृत्वं न सम्भवति। तथा विग्रहसम्बन्धिभिरेव ब्रह्मणि असम्भवद्भिर्धर्मैः आत्मानं तुष्टाव। इन्द्रः विग्रहसम्बन्धि, विग्रह नाम शरीरं, शरीरसम्बन्धिधर्मैः स्वात्मानं तुष्टाव, स्वस्य स्तुतिं करोति इन्द्रः। स्वस्य उपासनं विधाय तदर्थवादविधया
स्वस्यैव स्तुतिं करोति सः। तत्र स्तुतौ कथम् उपलभ्यते? शरीरधर्माः उपलभ्यन्ते। विग्रहसम्बन्धिभिरेव ब्रह्मण्यसम्भवद्भिर्धर्मैः शरीरधर्माः ब्रह्मणि न सम्भवन्ति इति ब्रह्मण्यसम्भवद्भिर्धर्मैः आत्मानं तुष्टाव। कथं? त्रिशीर्षाणं त्वाष्ट्रम् अहनम् अरुन्मुखान् यतीन् शालावर्गेभ्यः प्रायच्छन् इत्येवमादिभिः इति। तत्र अहं किं किं कृतवान् इति इन्द्रः वदति। त्रिशीर्षाणं त्वाष्ट्रम् अहनं। त्रिशीर्षा कश्चन असुरः, तं त्वाष्ट्रम् अहनं हतवान्। एकः महिमा। अपरः महिमा अरुन्मुखान् यतीन् शालावर्गेभ्यः। शालावर्गेभ्यः इति वा शालावर्गेभ्यः इति वा? वृकः असुरो न, शुनकविशेषः। अस्तु, शुनकविशेषः। तस्मै प्रायच्छम् इति। कान्? अरुन्मुखान् यतीन् यतयः। अत्र कथं व्याख्यानं नाम ऋत् नाम वेदः। ऋत् इति वेदस्य पर्यायः। ऋत् नाम शब्दः। प्रकृते वेदः स्वीक्रियते। ऋत् इत्युक्ते सामान्यतः शब्दः इति अर्थः। प्रकृते वेदः इति गृह्यते। अरुन्मुखाः इत्युक्ते ऋत् येषां मुखे न सन्ति, नास्ति। येषां यतीनां मुखे वेदवाक्यानि न सन्ति तान् यतीन् गृहीत्वा शालावर्गेभ्यः प्रायच्छम् इति वदति इन्द्रः। ज्ञातं खलु? तर्हि एतत् सर्वं शरीरकार्यं किल? शरीरकार्यम्। अतः अर्थवादेन भङ्ग्यन्तरेण धर्मो बोध्यते। यतयः इत्युक्ते वेदवाक्यं पुरस्कृत्य भाषणं कुर्युः। यत्किमपि स्वेच्छया वदन्ति चेत् तत् यतयः न भवन्ति। न तान् गृहीत्वा शालावर्गेभ्यः दत्तवान्। इति प्राणत्वं च इन्द्रस्य बलवत्वादुपपद्यते। अत्र प्राणः अस्मि इति वदति। तच्च तदपि इन्द्रस्य स्तुतौ उपयुज्यते। कुतः? इन्द्रः बलवान् इति कृत्वा प्राणत्वं च इन्द्रस्य बलवत्वादुपपद्यते। प्राणो वै बलम् इति हि विज्ञायते। प्राणस्य च बलस्य च इन्द्रो देवता प्रसिद्धा। बलस्य देवता भवति इन्द्रः। तस्मात् इन्द्रः प्राणः अयम् इति इदम् अपि वाक्यम् इन्द्रपरतया सम्यक् योजयितुं शक्यते। या च काचित् बलकृतिः इन्द्रकर्मैव तत् इति वदन्ति। या च काचित् बलकृतिः, बलेन कर्तव्यं यत्किञ्चित् कार्यं तत्सर्वम् इन्द्रस्यैव अनुग्रहेण भवति इत्यपि वदन्ति। प्राणाभिमानिनी देवता इत्यादिकमस्ति। प्राणाभिमानिनी देवता इति इन्द्रप्रसिद्धः। तस्मादिदं यद्यपि तत्र आरम्भे प्राणः इति प्राणवायुः परिगृह्यते इति पूर्वपक्षः प्रदर्शितः, परन्तु इन्द्रपरः पूर्वपक्षः एव अत्र मुख्यः अस्मिन् अधिकरणे इति वदन्ति। तत्र इन्द्रस्यैव इन्द्रः अत्र उपदिश्यते इत्येव मुख्यपूर्वपक्षः। तथैव भवति। यद्यपि पञ्चवृत्तिः प्राणः आदौ पूर्वपक्षिणा उपस्थापितः तावदेव, परन्तु अन्यत् सर्वम् इन्द्रस्य घटते। इन्द्रे योजयितुं शक्यते। इन्द्रस्यैव उपासनमिति स एव मुख्यपूर्वपक्षः। प्रज्ञात्मत्वमपि अप्रतिहतज्ञानत्वात् देवतात्मनः सम्भवति। प्रज्ञात्मत्वम् अचेतने वायौ न घटते, इन्द्रे घटते। तत्रापि
अप्रतिहतज्ञानत्वात् देवतात्मा खलु अयं तस्य ज्ञानप्रतिबन्धो नास्ति तस्मात् प्रज्ञात्मत्वमपि घटते अप्रतिहतज्ञानाः देवताः इति हि वदन्ति देवताः अप्रतिहतज्ञानाः इति प्रसिद्धिरस्ति निश्चिते च एवं देवतात्मोपदेशे हिततमत्वादिवचनानि यथा सम्भवं तद्विषयाण्येव योजयितव्यानि पश्यन्तु इन्द्रस्य उपासनम् इदानीं विधीयते इत्युच्यते चेत् तत् कथं हिततमं भवति इत्युक्ते भवति क्रममुक्तिद्वारा कथञ्चित् परम्परया वा मोक्षहेतुत्वात् न इन्द्रविषयत्वम् इदानीं निश्चितम् एतैः लिङ्गैः तर्हि अस्य वक्तुं शक्यते कस्य इन्द्रस्य मोक्षविषयत्वं प्राणायतेन साधनमिति अथवा परमपुरुषार्थत्वं वा अथवा परमपुरुषार्थसाधनत्वम् इति आम् तर्हि ब्रह्मविषयत्वं साधनेपि अस्ति तत्रापि अस्ति साधनत्वं ब्रह्मणि अस्ति ब्रह्मज्ञाने वा अस्ति इति मया उक्तं तद्विषयत्वमागतः खलु इदानीं साधनत्वम् इन्द्रियेपि अस्ति खलु मोक्षसाधनत्वम् इन्द्रियेपि अस्ति अस्ति तदेव उच्यते तद्विषयत्वमागतम् इन्द्रोपासनं परम्परया मोक्षसाधनम् इति वक्तुं शक्यते तर्हि ब्रह्मेव उच्यते इति निर्णयितुं शक्यते वा यथा पूर्वं न शक्यते इन्द्रे योजनीयमिति खलु उक्तम् इन्द्रोपासनं मोक्षस्य हेतुर्न इति अस्ति वा परम्परया हेतुर्भवेत् देवताविशेषस्य उपासनं कृत्वा भवेत् योजनीयं तावदेव अथवा हिततमत्वम् इत्यनेन मोक्ष एव हितम् इति त्यज्यताम् आपेक्षिकं हिततमत्वं भवति अन्यानि हितानि यानि वर्तन्ते साम् ऐहिकानि हितानि तदपेक्षया तथा किमपि कर्तव्यं हिततमत्वम् इत्युक्ते परमपुरुषार्थसाधनत्वम् इति परित्यज्य अर्थवर्णनं कर्तव्यं हिततमत्वादिवचनानि आनन्दः अजरः अमृतः तदपि योजनीयानि इन्द्रपरतया आनन्दः तत्र विलक्षणः आनन्दः वर्तते स्वर्गलोके अजरः अस्तु इन्द्रः आनन्दः अतएव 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 इन्द्रः आनन्दः अतएव मया उक्तं तत्र विलक्षण अत्रत्य आनन्दापेक्षया विलक्षणः आनन्दः अस्ति तादृश आनन्दात्मकः इन्द्रः अजरत्वं सम्यगेव अस्ति न तत्र त्वं जरया बिभेति न तत्र त्वम् अतएव जरया न बिभेति इति कठोपनिषदि वर्तते देवलोके जरा नास्ति अमृतत्वम् आपेक्षिकम् अमृतत्वमपि मरणं नास्ति कर्मफले नष्टे ततः प्रत्यागन्तव्यम् इति अन्यो विषयः परन्तु मरणम् इति नास्ति सामान्यतः नास्ति तस्मात् अमृतत्वम् आपेक्षिकं वा योजयितुं शक्यते एव तस्मात् आनन्दः इत्यनेन सर्वोपि जीवोपि स्वीकर्तुं शक्यते आत्मना एव आनन्दरूपत्वात् आनन्दरूपत्वात् आत्मनः अचेतनस्य व्यावृत्तिर्भवति तावदेव तत्र किं भवति अस्माकमपि आनन्दरूपत्वमस्ति आत्मनः जीवब्रह्मणोरैक्यं किल अतः आनन्दरूपत्वे न विवदितव्यं तथापि अध्यस्तं दुःखं बहु वर्तते इति कृत्वा आनन्दात्मकत्वम् अभिभूतम् इति भवति तदा तदा दुःखाध्यासवशेन आनन्दस्वरूपं विद्यमानमपि अभिभूतं क्रियते देवतात्मा यदा परिगृह्यते तस्य दुःखाध्यासो नास्ति स्वल्पः स्यात् अस्ति तावदेव स्वल्पः अतिस्वल्पः तथापि अस्मदपेक्षया विशेषो वर्तते खलु अतः सः ग्रहीतुं शक्यते तस्मात् वक्तुः किमस्ति वक्तुः इन्द्रस्य आत्मोपदेशात् प्राणो ब्रह्म इति न प्राणो ब्रह्म इति आक्षिप्य प्रतिसमाधीयते
प्राणो ब्रह्म इति प्राणशब्देन ब्रह्मग्राह्यम् इति यत् प्रथमसूत्रेण निर्णीतं तत् पुनः आक्षिप्य पुनः समाधानं दीयते। न वक्तुरात्मोपदेशादिति चेत् अध्यात्मसम्बन्धभूमा ह्यस्मिन्। पश्यन्तु, एतावता उपन्यासेन इन्द्रस्य ग्रहणे कोऽपि क्लेशो नास्ति इति भाति, परन्तु तत्रापि क्लेशो वर्तते इति इदानीम् उपपाद्यते। अध्यात्मसम्बन्धभूमा ह्यस्मिन्। भूमा नाम बाहुल्यम्। अध्यात्मसम्बन्धः अस्मिन् नाम अस्मिन् प्रकरणे अध्यात्मसम्बन्धः बाहुल्येन उपलभ्यते। तस्मात् परोक्षा इन्द्रदेवता गृहीतुं न शक्यते। अध्यात्मसम्बन्धो नाम कः? प्रत्यगात्मसम्बन्धः। जीवसम्बन्धः इत्यर्थः। प्रत्यगात्मसम्बन्धः इति जीवसम्बन्धः। परोक्षः कश्चन पदार्थः अत्र उपदिश्यते इति न भाति, किन्तु अस्माकमेव स्वरूपे अन्तर्गतं शरीरे वा मम आत्मनि मम शरीरे मत्सम्बन्धी इत्यर्थः, जीवसम्बन्धी। अत एव जीवकोटिः उत्थापिता। जीवसम्बन्धीनि अनेकानि लिङ्गानि सन्ति, प्रत्यगात्मसम्बन्धीनि अनेकानि लिङ्गानि अत्र सन्ति। अध्यात्मसम्बन्धः प्रत्यगात्मसम्बन्धः तस्य भूमा बाहुल्यम् अस्मिन् अध्याये उपलभ्यते। यावद्ह्यस्मिन् शरीरे प्राणो वसति तावदायुः इति। यावद्ह्यस्मिन् शरीरे प्राणो वसति। पश्यतु, प्राणशब्देन परमात्मा न स्वीकर्तव्यः, किन्तु इन्द्रः स्वीकर्तव्यः इति खलु इदानीं पूर्वपक्षिणा उक्तं। तर्हि अत्रापि प्राणशब्देन इन्द्रः स्वीकर्तव्यः स्यात्। अस्मिन् प्रकरणे प्राणः प्राणः इति उच्यमानः पदार्थः इन्द्रः इति आगच्छति। तर्हि अत्र क्लेशो भवति। यावद्ह्यस्मिन् शरीरे प्राणो वसति तावदायुः, अत्र इन्द्रः इत्यर्थो वा? वसति तावत्पर्यन्तम् आयुः इति वा? तथा न। अत्र प्राणः इति शब्दः पञ्चवृत्तौ प्राणे प्रयुक्तः इति ज्ञायते। यावत्पर्यन्तं प्राणसञ्चारः शरीरे अस्ति तावत्पर्यन्तम् आयुरस्ति इति खलु वाक्यार्थः। एवं क्लेशः अस्मिन् प्रकरणे सर्वस्यापि सूचकानि लिङ्गानि भवन्ति। यावत् ह्यस्मिन् शरीरे प्राणो वसति तावदायुः इत्यस्ति। आयुः इत्युक्ते लोके आयुः इति किमुच्यते? जीवनं। जीवनं शरीरसम्बन्धितया अस्माकं व्यवहारः न तथा नास्ति। झटित्येव अत्र यावद्ह्यस्मिन् शरीरे प्राणो वसति इत्युक्ते इन्द्रः इति अर्थो न लभ्यते। इति प्राणस्यैव प्रज्ञात्मनः प्रत्यग्भूतस्य आयुष्प्रदानोपसंहारयोः स्वातन्त्र्यं दर्शयति, न देवताविशेषस्य पराचीनस्य। पश्यतु, प्राणस्यैव प्रज्ञात्मनः। किं भवति? प्रज्ञात्मनः इति कथनेन चेतनः प्रतीयते। प्रज्ञात्मनः। अतः भूतप्राणोपि न निर्णेतुं शक्यते। भूतप्राणाय पञ्चवृत्तिप्राणोपि ग्रहीतुं न शक्यते। पञ्चवृत्तिः वायुरपि ग्रहीतुं न शक्यते। एवं किञ्चित् प्रतीयते किल? प्रज्ञात्मनः इत्युक्तत्वात् प्राणस्यैव प्रज्ञात्मनः प्राणस्य प्रत्यग्भूतस्य आयुष्प्रदानोपसंहारयोः स्वातन्त्र्यं दर्शयति। आयुष्प्रदानस्य उपसंहारस्य च। आयुः प्रदीयते, आयुः उपसंह्रियते। आयुष्प्रदानोपसंहारयोः आयुर्दातृत्वम् आयुरुपसंहर्तृत्वम् एतस्मिन् स्वातन्त्र्यं दर्शयति। इदानीं न देवताविशेषस्य पराचीनस्य कस्यचित् परोक्षस्य यत्र कुत्रापि विद्यमानस्य बहिस्थितस्य देवताविशेषस्य न प्रतीयते।
तथा अस्तित्वे च प्राणानां निःश्रेयसम् अध्यात्ममेव इन्द्रियाश्रयं प्राणं दर्शयति। अस्तित्वे च प्राणानां नाम प्राणानाम् अस्तित्वे च निःश्रेयसम् इत्यध्यात्ममेव इन्द्रियाश्रयं प्राणं दर्शयति। प्राणानाम् इन्द्रियाणां कार्यं कुर्वन्ति नो चेत् कार्यं न कुर्वन्ति। यदा प्राणः उद्गच्छति सहैव इन्द्रियाण्यपि उद्गच्छन्ति इति श्रुतिरस्ति। निःश्रेयसम् इत्युक्ते अथातो निःश्रेयसादानम् इति श्रुतिरस्ति। तदादाय निःश्रेयसम् इति शब्दः प्रयुक्तः। अथातो निःश्रेयसादानम् इत्युक्ते अत्र निःश्रेयसशब्देन किं भवति बहिर्गमनं विवक्षितं। प्राणः मुख्यप्राणः यावत्पर्यन्तं तिष्ठति तावत्पर्यन्तम् इन्द्रियाणि तिष्ठन्ति। यदा मुख्यप्राणः अपगच्छति ततः परम् इन्द्रियाणां निःश्रेयसमेव, अत्र बन्धनं नास्ति। मुख्यप्राणः पञ्चवृत्तिप्राणः तदपि अस्ति अत्र, तदपि श्रूयते इति अत्र निर्णयार्थं नोच्यते। इन्द्रो न तावदेव इदानीम् इन्द्रो न अवगतं वा? प्राणानाम् अस्तित्वे निःश्रेयसम् इति पदप्रयोगः किमर्थं कृतः इत्युक्ते तत्र श्रुतौ तथा अस्ति। सत्यं, तदेव मयापि उक्तं। न अथ निःश्रेयसम् इति प्राणानाम् एवं किल अस्तित्वे च प्राणानां न श्रुतौ किमस्ति अत्र रत्नप्रभां पश्यतु। अस्तित्वे स्थितौ प्राणानाम् इन्द्रियाणां स्थितिः इत्यर्थतः श्रुतिमाह अस्तित्वे इति। अथातो निःश्रेयसादानम् इत्याद्या श्रुतिः। अतः निःश्रेयसादानम् इत्युक्ते इदं कौशीतकी उपनिषदि वर्तते, अतः अस्माकं परिचितं नास्ति, तद् द्रष्टव्यम्। एवं चिन्तयामि, यदि प्राणानां ग्रहणं प्राणाः न तिष्ठन्ति तर्हि इन्द्रियाणां निःश्रेयसं भवति इत्युक्ते इतः स्वातन्त्र्यं बहिर्गमनं भवति। तस्मिन् अर्थे उक्तमिति चिन्तयामि, पुनः दृष्ट्वा वदामि। अस्तु, तथा प्राण एव प्रज्ञात्मा इदं शरीरं परिगृह्य उत्थापयति इति। प्राण एव प्रज्ञात्मा इदं शरीरं परिगृह्य उत्थापयति इति तु इन्द्रे घटते इति कथञ्चित् उक्तं भवता। इन्द्र एव तत्र बलस्य अधिष्ठातृदेवता, प्राणस्य अधिष्ठातृदेवता इति। परन्तु तदपेक्षया मुख्ये प्राणे सम्यक् घटते खलु। प्राण एव प्रज्ञात्मा इदं शरीरं परिगृह्य उत्थापयति। मुख्ये प्राणे वा प्रत्यगात्मनि वा जीव एव खलु स्वातन्त्र्येण नियमनं करोति, इदानीम् इतः उत्थातव्यम्, इदानीं न उत्थातव्यम् इत्यादिकं शरीरस्य नियमनं करोति। शरीरस्वामी जीवः। प्राण एव प्रज्ञात्मा शरीरं परिगृह्य उत्थापयति इति। न वाचं विजिज्ञासीत वक्तारं विद्यात् इति च उपक्रम्य तद्यथा रथस्य अरेषु नेमिरर्पिता नाभौ अराः अर्पिताः एवमेव एताः भूतमात्राः प्रज्ञामात्रा स्वर्पिताः प्रज्ञामात्राः प्राणे अर्पिताः। स एष प्राण एव प्रज्ञात्मा आनन्दः अजरः अमृतः इति विषयेन्द्रियव्यवहार अनभिभूतं प्रत्यगात्मानमेव उपसंहरति। इदं सर्वं जीवलिङ्गं, प्रत्यगात्मलिङ्गं। स मे आत्मेति विद्यात् इति च उपसंहारः। प्रत्यगात्मपरिग्रहे साधुः न पराचीनपरिग्रहे। कथमुक्तं पश्यतु।
न वाचं विजिज्ञासीत वक्तारं विद्यात् वक्ता तु जीवः प्रत्यगात्मा इति कृत्वा प्रत्यगात्मनि घटते वक्तृत्वं प्रत्यगात्मनः धर्मः जीवस्य तस्मात् जीवः इति पक्षः लभ्यते अनन्तरं तद् यथा रथस्य अरेषु नेमिरर्पिता रथस्य रथचक्रं भवति खलु तस्य अराः इति भवन्ति एवं चक्रस्य फोक्स् तदेव रथस्य अरेषु नेमिरर्पिता नेमिः इत्युक्ते बाह्यचक्रं परिधिः अन्तः एकं नाभिः इति भवति तत्र एवम् अराः भवन्ति बहिः एकं चक्रं भवति तत्र बाह्यं चक्रं कुत्र अर्पितमस्ति अरेषु अर्पितमस्ति अराः कुत्र नाभौ नाभिः नाम अन्तः विद्यमानं चक्रं तत्र अर्पिताः इदम् उदाहरणम् एवमेव एताः भूतमात्राः प्रज्ञामात्रास्वर्पिताः प्रज्ञामात्राः प्राणे अर्पिताः इति प्रत्यगात्मनि आयाति प्रज्ञावृत्तयः प्रज्ञामात्राः इत्यनेन वृत्तयः अन्तःकरणवृत्तयः स्वीक्रियन्ताम् विषयाः वृत्त्यधीनाः वृत्तिस्तु प्रत्यगात्माधीना प्राणशब्देन अत्र प्रत्यगात्मा ग्राह्यो भवति अकस्मात् अन्यथा योजयितुं न शक्यते झटिति अत्र प्रत्यगात्मनः ग्रहणं कर्तव्यम् इति आगमिष्यति स एष प्राण एव प्रज्ञात्मा इति वदति अत एव प्रज्ञास्वरूपः सः प्रज्ञामात्राः अत्र अर्पिताः प्रज्ञामात्राशब्देन वृत्तयः स्वीक्रियन्ते प्रज्ञामात्राः अत्र अर्पिताः भवन्ति एतदधीनाः भवन्ति कुतः अयं प्रज्ञास्वरूपः स एष प्राण एव प्रज्ञात्मा अजरः अमृतः जीवः अजरः अमृतः इति कथमुच्यते इत्युक्ते मोक्षं प्राप्नोति यदा तदा अजरः अजरत्वप्राप्तियोग्यः अमृतत्वप्राप्तियोग्यः खलु जीवः एवञ्च योग्यतामादाय तस्य अजरत्व अमृतत्वादि व्यवहारः कर्तुं शक्यते नास्ति एव स्वरूपतः अस्ति एव तदादाय श्रुत्या व्यवहृतम् इति स्वीकर्तुं शक्यते इति विषयेन्द्रियव्यवहार अनभिभूतं प्रत्यगात्मानमेव उपसंहरति विषयेन्द्रियव्यवहार अनभिभूतत्वे सति अजरत्वम् अमृतत्वं च भवति जीवस्य विषयैः इन्द्रियैः सह सम्बन्धवशात् खलु जरा मरणम् इत्यादिकं तद् असम्बन्धे अजरत्वम् अमृतत्वं च जीवस्य एव वक्तुं शक्यते इति कृत्वा जीव एव अत्र जैवेन रूपेण आत्मा ग्राह्यः आत्मा इति कथनेपि तत्र परमात्मा अथवा जीवः इति द्वेधा कोटिं कुर्वन्ति खलु जीवत्वेन रूपेण जीवः अथवा जीवत्वेन रूपेण आत्मा विवक्षितो वा परमात्मत्वेन रूपेण आत्मा विवक्षितो वा इति विभजनीयमस्ति तस्मात् अत्र एतत् सर्वं यदा पश्यामः तर्हि जीव एव अत्र विवक्षितः जीवत्वेन रूपेणैव अत्र आत्मा प्रतिपाद्यते उपास्यत्वेन न तु देवताविशेषत्वेन इत्युक्ते किं भवति देवताविशेषोपि जीव एव खलु तर्हि कथम् इयं कोटिः तथा एवं जीवत्वेन इत्यस्य अर्थः अयमर्थः यः उपास्ते सः स्वस्यैव स्वरूपम् उपासीत इत्यर्थः एवं पूर्वपक्षिणाम् आशयः जीवः उपास्यः इति यदा यत्र यत्र अधिकरणे पूर्वपक्षः आयाति स्वात्मानमेव उपासीत इति एतत् सूचनाय एव इन्द्रोऽपि माम् उपास्व इति वदति इति सः स्वमेव उपासितवान् अवगतं वा पूर्वपक्षे पूर्वपक्षः नाम पूर्वपक्षः जैवेन रूपेण उपास्यः इति वदति पूर्वपक्षे अत्र पूर्वपक्षः देवताविशेषत्वेन इन्द्रः उपास्यः जैवेन रूपेण स्वस्यैव न चतुर्था एव कोटिः इन्द्रः उपास्यः अथवा जीवः उपास्यः अथवा
प्राणः उपास्यः अथवा परमात्मा उपास्यः अत्र इन्द्रोऽपि कश्चन जीवः परन्तु अत्र जीवः उपास्यः इति पक्षस्य अयम् आशयः यः उपास्ते उपासकः सः स्वस्यैव आत्मस्वरूपम् उपासीत इति इन्द्रः माम् उपास्व इति किमर्थम् उपदिशति इत्युक्ते मयापि तथैव कृतम् इति सूचनाय सङ्गच्छते खलु मयापि तथैव कृतम् इन्द्रमुपास्व इत्यर्थो न त्वया त्वदीयमेव स्वरूपम् उपासनीयं मयापि तथैव कृतम् एवं योजयितुं शक्यते इयमेका कोटिः पश्यतु नागतम् अर्थात् लभ्यते इति एवं वक्तुं शक्यते यस्मात् अहं तदभिन्नः तस्मात् माम् उपास्य तावत्पर्यन्तं नापेक्षते तावत्पर्यन्तं नापेक्षते माम् उपास्य इति स्वात्मानम् उपास्य इति विवक्षितं किन्तु माम् उपास्य इति यदि वदेत् सः तर्हि अभेदः खलु न तथा अभेदविवक्षा नास्ति अभेदविवक्षायां कृतायां पुनः जीवत्वं नास्ति अभेदविवक्षा न आनेतव्या अभेदविवक्षा आनीता चेत् ततः परं जीवत्वं नास्ति तस्य जीवत्वेन रूपेण स्वरूपं संरक्ष्य अभेदादिकम् अनालोच्य उपासीत इत्येव अभिप्रायो वक्तव्यः वक्तृत्वादिकमपि न सम्भवति निर्गुणे पर्यवसानं भविष्यति तथा मास्तु निर्गुणे पर्यवसानम् अकृत्वा जीवस्यैव अजरत्वम् अमृतत्वम् इत्यादिकं वर्तते खलु जीवस्य स्वरूपेण मरणमस्ति वा न हि जीवो म्रियते इति श्रुतेः मरणं नास्ति शरीरसम्बन्धात् खलु जरामरणादिकं तत् परित्यज्य जीवस्यैव स्वरूपम् अमृतत्वम् अमृतत्व अजरत्वादि स्वरूपेण जीवस्यैव उपासनं कुरु इति इन्द्रेण उक्तम् इति कुतो न अवगन्तव्यम् इत्येव भवतु एवञ्च जीवपरः पूर्वपक्षः सम्यक् आनीतः स मे आत्मेति विद्यात् इति च उपसंहारः यः सः इत्युक्ते यः उपास्यः सः मम आत्मा इति विद्यात् इत्यस्ति अनेनापि किं ज्ञायते जीवः स्वस्यैव स्वरूपम् उपास्यम् इति ज्ञायते एवञ्च जीवः उपास्यः इत्युक्ते लोके ये जीवाः भवन्ति ते सर्वे उपास्याः इति न स्वस्यैव स्वरूपं प्रत्यगात्मा उपास्यः इत्यर्थः स मे आत्मा इति विद्यात् इति च उपसंहारः प्रत्यगात्मपरिग्रहे साधुः न पराचीनपरिग्रहे पराचीनायाः देवतायाः परिग्रहे तथैव न तथा न यः उपासकः सः उपास्यं स्वरूपं मम आत्मा इति मत्वा उपासनं कर्तव्यम् एवं वक्तुं शक्नोति खलु मम इत्युक्ते इन्द्रस्य इत्यर्थो न तदेव मम आत्मा इत्युक्ते इन्द्रः वदति परन्तु इन्द्रः इत्यर्थो न भवता मम आत्मा इति चिन्तनीयम् इत्युक्ते मम इत्यनेन भवान् एव खलु स्वीकर्तव्यः भवता यदा उपासनं क्रियते मम आत्मा इति उपासनं कर्तव्यं मम आत्मा इति विद्या इत्युक्ते स्वस्यैव आत्मा इति विद्या इन्द्रस्य आत्मा इति न जायते किल अर्थः लभ्यते मम इति उपासक एव मम आत्मा इति चिन्तयतु भोः इत्युक्ते मम इति न तव इत्येव इदम् अध्ययनं मम कार्यम् इति चिन्तयतु भवान् इत्युक्ते मम कार्यमिति वा तव कार्यमिति तद्वत् उपदेशः स मम आत्मा इति विद्यादिति च उपसंहारः प्रत्यगात्मपरिग्रहे साधुः न पराचीनपरिग्रहे अयम् आत्मा ब्रह्म सर्वानुभूः इति च श्रुत्यन्तरम् अयम् आत्मा ब्रह्म सर्वानुभूः इति च श्रुत्यन्तरं तस्मात् अध्यात्मसम्बन्धबाहुल्यात् ब्रह्मोपदेशे एवायं न देवतात्मोपदेशः कुत्र आगतम् इदानीं ब्रह्मोपदेशः इति आगतं वा जीवोपदेशः इति आगतं वा
उभयत्र योजयितुं शक्यते इदानीं यदुक्तं उभयत्र योजयितुं शक्यते मया इदानीं जीवपरतया योजितम् इदं सर्वं पुनः उत्थापयति जीवमुख्यप्राणलिङ्गान् नेति चेन्न उपासात् त्रैविध्यात् इति अग्रिमं सूत्रमस्ति शास्त्रदृष्ट्या उपदेशः जीवस्य लिङ्गानि सन्ति खलु अत्र इदानीं यद्यदुक्तं तत्सर्वं ब्रह्मणि योजयितुं शक्यन्ते जीवे वा योजयितुं शक्यन्ते इन्द्रे योजयितुं न शक्यन्ते तत्रैव इदानीं तात्पर्यं मया सर्वम् इदानीं जीवे योजितं ब्रह्मणि योजयितुं न शक्यन्ते वा शक्यन्ते पुनः पश्यामश्चेत् इदानीं यद्यदुक्तं निर्गुणे ब्रह्मण्यपि योजयितुं शक्यन्ते अवगतं खलु तस्मात् यद्यपि मया इदानीं वर्णितं जीवप्रतया योजनं कृतं पुनः भवन्तः यदि पश्यन्ति निर्गुणब्रह्मणि योजनं कर्तव्यम् इति धिया यदि इमानि लिङ्गानि यदि पश्यन्ति निर्गुणब्रह्मणि योजयितुं शक्यन्ते भवद्भिः उभयथा योजयितुं शक्यन्ते तथा च इदम् अवगन्तव्यं ब्रह्म इति व्यापकम् इत्यर्थे बृहत्वात् जीवप्रतया योजयितुं शक्यन्ते ब्रह्म इति तु श्रुतिप्रसिद्ध्यनुसारेण परमात्मा इत्यपि योजयितुं शक्यन्ते सर्वानुभूः सर्वमनुभवति सर्वमनुभवति सर्वप्रकाशकः इति च श्रुत्यन्तरं तस्मात् अध्यात्मसम्बन्धबाहुल्यात् ब्रह्मोपदेशे एव अयं न देवतात्मोपदेशः इदानीं भाष्यकारस्य तात्पर्यं कुत्र इत्युक्ते भाष्यकारस्य इति न सूत्रकारस्य एव न वक्तुरात्मोपदेशादिति चेत् अध्यात्मसम्बन्धभूमा ह्यस्मिन् इत्यनेन देवतापरत्वम् अत्र न शक्यते इत्येव जीवपरम् इति वा वक्तव्यं ब्रह्मपरम् इति वा वक्तव्यं देवतात्मपरम् इन्द्रपरत्वं व्यावर्तयितुमेव एतावान् उपन्यासः इति मन्तव्यम् इन्द्रपरत्वम् अत्र नास्ति एतावता ग्रन्थेन इन्द्रपरत्वस्य सम्यक् खण्डनं कृतम् एतत् सर्वं पर्यालोच्यते चेत् इदम् इन्द्रपरम् इति तु न अवश्यं न भाति कानिचित् लिङ्गानि प्रत्यगात्मनि जीवे अत्यन्तं स्वरसानि दृश्यन्ते कानिचित् लिङ्गानि परमात्मनि ब्रह्मणि अत्यन्तं स्वरसानि गृह्यन्ते ईषत् एवं किञ्चित् कथञ्चित् योजनं क्रियते चेत् जीवे वा योजयितुं शक्यन्ते ब्रह्मणि वा योजयितुं शक्यन्ते कथमपि इन्द्रदेवतायां योजयितुं न शक्यन्ते एतदर्थमेव अत्र भाष्यम् इत्येव इन्द्रस्तु न इति निर्णीतम् इति मन्यताम् एतावता ग्रन्थेन इन्द्रो न इन्द्रः अत्र उपास्यो न इत्येतावन् मात्रं निर्णीतम् श्वः पश्यामः वासनायाः आलम्बनं आलम्बनमेव खलु इदानीं विचार्यमाणमस्ति उपासनायाः आलम्बनं नाम उपास्यम् इत्यर्थः किं इन्द्रस्य उपासनं चेत् अत्र ये धर्माः उक्ताः ते सर्वे इन्द्रे चिन्तनीयाः यदि प्रत्यगात्मनः तर्हि प्रत्यगात्मनि चिन्तनीयाः यदि परमात्मा तर्हि परमात्मनि चिन्तनीयाः तावदेव एते धर्माः आलम्बनं नाम उपास्यम् इत्यर्थः उपासनायाः विषयः आलम्बनशब्दस्य विषयपरत्वात् उपासनायाः आलम्बनं नाम उपास्यम् किं प्रतीकोपासनस्थले इदानीम् इदं प्रतीकोपासनं न प्रतीकोपासनस्थले प्रतीकम् आलम्बनमिति उच्यते प्रतीकम् आलम्बनमित्युच्यते प्रतीकं प्रतीके अन्यदृष्टिः अध्यस्यते इति अत्र इदं प्रतीकोपासनं न आलम्बनमिति सामान्यतः उपास्यम् इत्यर्थे आलम्बनमिति वक्तुं शक्यते आलम्बनशब्दस्य विषयः इत्यर्थः सम्पदुपासनस्थलेपि इदं सम्पदुपासनं प्रतीकोपासनं न इदानीम् इन्द्रः उपास्यः इन्द्रः एतैः धर्मैः उपास्यः तावदेव
इन्द्र एव उपास्यः उपासनायाम् इन्द्रः प्रतीकं न इन्द्र एव उपास्यः नो चेत् परमात्मा एव उपास्यः एतैः धर्मैः तावदेव एवं तथैव अल्पे महत् उत्कृष्टदृष्टिः इत्यादिकं नियमो नास्ति अस्ति तत्र तथा लिखन्ति बहुत्र तथा दृश्यते परन्तु उत्कृष्टधर्मविशिष्टरूपेण चिन्तनं कर्तव्यं विहितधर्मविशिष्टरूपेण चिन्तनं कर्तव्यं तावदेव अथवा इदं प्रतीकं न इदं प्रतीकं किं प्रतीकम् अत्र प्रत्यगात्मा प्रतीकं वा नास्ति तथा नास्ति अहं प्राणः इति वा कः प्राणो नाम कः तर्हि एवं विवक्षा नास्ति एतत् कथम् उपासनस्य स्वरूपमिति अन्ते निर्णयो भविष्यति तदानीं वदामि तद्विषये पुनः चिन्तयामः अत्र अन्तिमसूत्रे एतद्विषये कुत्र किं दृष्टिः कथम् उपासनस्य स्वरूपम् इति अग्रे निर्णयार्थं विचारः अस्ति तदानीं स्पष्टीभवति तथा इदानीं तत्र चिन्तनं मास्तु अहं चिन्तयामि अहङ्ग्रहोपासनम् इदम् इत्यपि वक्तुं शक्यते इति चिन्तयामि अहङ्ग्रहोपासनमिति अपरः प्रकारः उक्तः सम्पदुपासनापेक्षया ईषद्विलक्षणः इति वक्तुं शक्यते अविद्यमानधर्मवत्वमिति निर्बन्धो नास्ति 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 किमर्थम् अविद्यमानधर्मः इति किमर्थं विद्यमानधर्मो भवतु विद्यमान एव धर्मो भवतु नाम समसत्ताकधर्मो भवतु को विरोधः समसत्ताकधर्मो भवतु चतुर्भुजो विष्णुः इति भवता उपासनं क्रियते इति मन्यतां तस्य चतुर्भुजत्वं समसत्ताकं भवतु को विरोधः विषमसत्ताकं भवेत् इति निर्बन्धो नास्ति उपास्यस्य धर्मस्य विद्यमानत्वनियमोपि नास्ति विद्यमानत्वनियमोपि नास्ति अविद्यमानत्वनियमोपि नास्ति समसत्ताकं वा विषमसत्ताकं वा अधिकसत्ताकमपि भवति अधिकसत्ताकमपि भवेत् किल भवति ब्रह्मतादात्म्यचिन्तनमिति क्रियते मन्यताम् अधिकसत्ताकं तु ब्रह्मैव पारमार्थिकं तत्तादात्म्यं चिन्त्यते जीवे इदम् अधिकसत्ताकस्य तादात्म्यचिन्तनं तस्मात् उपास्यस्य सत्तायां नियमो नास्ति इत्येव कापि सत्ता भवति अस्तु